अद्य मम नाम चैतन्यः। अद्य अहम् एकं कथां वदामि। चतुर्काकः। एकः काकः अस्ति। काकस्य पिपासा अस्ति। काकः अत्र पश्यति जलं नास्ति, तत्र पश्यति जलं नास्ति, सः सर्वत्र पश्यति, कुत्रापि जलं नास्ति, शान्तः भवति। सः वृक्षे उपविशति, तस्य ध्यानं अधगच्छति। सः वृक्षस्य एकं घटं पश्यति, घटे किञ्चित् जलम् अस्ति, चिन्तयति, कथम् अहं जलं पिबामि। काकः एकम् उपायं करोति। काकः शिलाखण्डं स्वीकरोति, घटे स्थापयति, जलम् उपरि आगच्छति। काकः पुनः पुनः शिलाखण्डं जले क्षिपति, जलम् उपरि आगच्छति। काकः जलं पिबति। काकः